श्रीदिशङ्कराचार्यविरचित श्रीसुब्रह्मण्यभुजङ्गम् सदा बालरूपापि महादंति वक्त्रापि महादन्तिवक्त्रापि पञ्चास्यमान्या विधीन्द्रादिमृग्य गणेशाभिधा मे विधत् श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्धं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्य हृदि द्योतते मे गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महचित्तगेहम् महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा संनिधानं मानवामे भवाम्भोधिपारं गतास्ते तदैव इतिव्यञ्जयन्सिन्धुतीरे यास्ते तमिडे पवित्रं पराशक्तिपुत्रम् यथाब्धे लयं यान्ति तुङ्गास्तथैवा पतः सन्निधौ सेवता मे तीवोर्मिपङ्क्तेरुणां दर्शयन्तं सदा भावये हृत्सरोचे गुहन्तम् गिरौ मन्निवासे धिरूढा येऽधिरूढा स्तदा पर्वते राजते तेऽधिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढः सदेवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासा लसन्तं जनार्तिं हरन्तं श्रयामो गुहन्तम् लसत्स्वर्णगेहे स्वर्णगेहे नृणाम् कामदोहे सुमस्तोमसञ्छन्नमाणिक्यमं चे समुद्यत्सहस्रार्कतुल्यप्रकाशम् सदा भावये कार्तिकेयं सुरेशम् रणद्धं सके मञ्जुलेऽत्यन्तशोणे मनोहारिलावण्यपीयूषपूर्णे मनः षट्पदो मे भव क्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानं क्वणत्किङ्किणी लसद्धे मपट्टेन विद्योतमानं भावये स्कन्दते दीप्यमानं। पुलिन्दे सकन्याघन भोगतुङ्गस्तनालिङ्गनासक्तकाश्मीररागम् नमः नमस्याम्यहं तारकारे तवोरः स्वभक् तावने सर्वदा सानुरागम् विधौ धृताण्डान् निरस्ते भषुण्डान्द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदा षण्मृगङ्का यदि स्युः समुद्यन्तये वस्थिताश्चेत् समन्तात् सदा पूर्णबिम्बाः कलङ्कैश्च हीनास्तदा त्वन्मुखानाम् ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः च कटाक्षा बलीभृङ्गसङ्घोज्वलानि सुधास्यन्दिबिम्बाधराणि ससूनो तवालोकयेषण्मुखाम्भोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यं दिशुद्वादशस्वीक्षणेषु मयिषत्कटाक्षः सकृत् पातितश्चे भवेद्दे दयाशीलकानामहानिः सुताङ्गोद्भवो मेसि जीवेति षड्दा जपन्मन्त्रमीशो मुदा जिघ्रते यान् जगद्भारभृद्भ्यो जगन्नाथ किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिरामश्चलत्कुण्डलश्रीलसद्गण्डभागः कटौ पीतवासाः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेति हस्तान् प्रसार्य ह्व्यातराच्छाङ्करे मातुरङ्कात् समुत्पत्यतातं श्रयन्तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिम् कुमारे शसूनो गुहस्कन्दसेनापते शक्तिपाणि मयूराधिरूढ पुलिन्दात्मजाकान्तभक्तार्तिहारिन् प्रभोतारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कफोद्गारि वक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीम् द्रुतम् मे दयालो भवाग्रे गुहत्वम् कृताम् तस्य दूतेषु चण्डेषु कोपादहच्चिन्धिभिन्धीति माम् तज्जयत्सु मयूरं समारुह्यमाभैरितित्वं पुरः शक्तिपाणिर्ममायाहि शीघ्रम् प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारं न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्ष सहस्राण्डभोक्ता त्वया सूरनाम हतस्तारकः सिंहवक्त्रश्च दैत्यः ममान्तहृदिस्तं मनः क्लेशमेकं न किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्ो भवान्दीनबन्धुस्त्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लप्तबाधं ममाधिं द्रुतं नाशयो मा सुतत्वम् अपस्मारकुष्टक्षया प्रमेह ज्वरान्मादबुल्मादिरोगामहान्तः पिसा पिसाचाश्च सर्वे भवत्पत्रभूतिम् विलोक्यक्षणातारकारे द्रवन्ते दृशिस्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तिर्मुखे मे पवित्रम् सदा तच्छरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलिना ममाशेषभावाः मा मुनीना मुताहो भक्तिभाजा भक्तिभाजामभीष्टप्रदा सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने गुहादेवमन्यं न जाने न जाने कलत्रम् सुता बन्धुवर्गः पशुर्वा नरो वाथनारीगृहे ये मदीयाः यजन्तो नमन्तः स्तुवन्तो भवन्तं स्मरन्तश्च ते सर्वे कुमार मृगाः पक्षिनो च दुष्टा स्तता व्याधयो बाधकाये मदङ्गे भवच्छक्ति सुदूरे विनश्यं तु ते जनित्री पिता च स्वपुत्रापराधं सहेते न किं देवसेनाधिनाथः अहं चातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश नमः केकिने शक्तये चापितुभ्यम् नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशायतुभ्यं पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमं जयापारधामं जयामोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जय त्वं सदा मुक्तिदानेशूनो भुजङ्गाख्यवृत्तेन क्लब्धं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायु लभे स्कन्दसायुज्यमन्ते सः लभेत् स्कन्दसायुज्यमन्ते सः